नमो नमः विद्यार्थी मित्रों, आज हम सीखेंगे स्टैंडर्ड 10 संस्कृत लेसन नंबर 4 फुल सॉल्यूशन विथ एक्सप्लेनेशन। लेसन नंबर 4 जनार्दनस्य पश्चिमः संदेशः। लेसन नंबर 4 द फाइनल मैसेज ऑफ श्री कृष्ण। क्वेश्चन नंबर 1 चूज द करेक्ट आंसर फ्रॉम द गिवन अल्टरनेटिव्स। फर्स्ट यदुकुलप्रवालः कः? उत्तरम् अभिमन्युः। सेकेंड MCQ अभिमन्युः कस्य पुत्रः आसीत्? आंसर अर्जुनस्य। थर्ड अभिमन्योः मातुलः कः? आंसर इज जनार्दन। फोर्थ MCQ शान्तं पापं इति कः वदति? उत्तरं घटोत्कचः। फिफ्थ वयं दूतघातकाः न इति वाक्यं केन कथितम्? उत्तरं दुर्योधनेन। सिक्स MCQ चक्रायुधः कः? आंसर जनार्दनः। सेवंथ भवन्तः डैश अपि क्रूरतराः। आंसर राक्षसेभ्यः। एट्थ कृतान्तः शब्दस्य कः अर्थः? उत्तरं यमराजः। क्वेश्चन नंबर 2 एकवाक्येन संस्कृतभाषायाम् उत्तरं लिखत मीन्स आंसर इन वन संस्कृत सेंटेंस। फर्स्ट घटोत्कचः कस्य संदेशं नयति? उत्तरं घटोत्कचः जनार्दनस्य संदेशं नयति। सेकंड अभिमन्युः कं द्रष्टुं स्वर्गम् अभिगतः? उत्तरम् अभिमन्युः पितामहं मीन्स पाण्डुराजं द्रष्टुं स्वर्गम् अभिगतः। थर्ड कुत्र सुप्तान् भ्रातॄन् निशाचराः न दहन्ति? उत्तरं जतुगृहे सुप्तान् भ्रातॄन् निशाचराः न दहन्ति। फोर्थ घटोत्कचः कस्य वचनात् दूतः भवति? उत्तरं घटोत्कचः जनार्दनस्य मीन्स पितामहस्य वचनात् दूतः भवति। नंबर 3 अधोलिखितानां कृदन्तानां प्रकारं लिखत। नेम द टाइप ऑफ फॉलोइंग कृदंत। फर्स्ट श्रोतव्यः विध्यर्थक कर्मणि कृदन्तम्। सेकंड परित्यज्य पूर्वकालकं ल्यबन्तं धातुसाधितम् अव्ययम् और संबंधक भूतकृदंत। थर्ड अभिगतः त प्रत्यांतान् कर्तरि भूतकृदन्तम्। फोर्थ अपसृत्य पूर्वकालकं ल्यबन्तं धातुसाधितम् अव्ययम् अथवा संबंधक भूतकृदंत। फिफ्थ द्रष्टुं हेत्वर्थकं धातुसाधितं तुमन्तम् अव्ययम्। फिफ्थ काङ्गिक्षतं कर्मणि भूतकालवाचकं धातुसाधितं विशेषणम् अथवा कर्मणि भूतकृदन्तम्। क्वेश्चन नंबर 4 संधि विच्छेदं कुरुत डिसॉल्व द संधिस। घटोत्कचोऽहं घटोत्कचः प्लस अहम। शकुनि रेषः मीन्स शकुनिः प्लस एषः। दूतो अहमस्मि मीन्स दूतः प्लस अहम प्लस अस्मि। फोर्थ दूत इति दूतः प्लस इति। नंबर 5 समास प्रकारं लिखत। नेम द टाइप ऑफ द कंपाउंड। फर्स्ट कुरुकुल प्रदीपः इट इज अ षष्ठी तत्पुरुष समासः। चक्रायुधः इट इज अ बहुव्रीहि समासः। पुत्र शोक समुस्थितः षष्ठी तत्पुरुष समासः। धृतराष्ट्रः बहुव्रीहि समासः। रेखांकित पदानां स्थाने प्रकोष्ठात् उचितं पदं चित्वा प्रश्नवाक्यं रचयत।
choose the correct word from the brackets to replace the underlined word and make interrogative sentences. Options are given. कस्य केन कीदृशः कं किमर्थं. First, घटोत्कचः पितामहम् अभिवादयति. उत्तरं घटोत्कचः कम् अभिवादयति. Second, त्वं युद्धार्थं न आगतः. उत्तरं त्वं किमर्थं न आगतः. Third, वयं दूतघातकाः न. उत्तरं वयं कीदृशाः न. Fourth, जनार्दनस्य पश्चिमः सन्देशः श्रोतव्यः. उत्तरं कस्य पश्चिमः सन्देशः श्रोतव्यः. Question number 7. उदाहरणानुसारं नामरूपस्य परिचयं कारयत्. फर्स्ट, नामरूपं वचनात् शब्दः वचन, लिंगं नपुंसकलिंगं, विभक्तिः पंचमी विभक्ति and वचनम एकवचनम. You have to read all the words in this way. Question number 8. धातुरूपाणां परिचयं कारयत्. धातुरूपं गच्छ, मूलधातुः गम, पदं परस्मैपदं, कालः अर्थः आज्ञार्थ, पुरुषः मध्यम and वचनम एकवचनम. You have to read all the words in this way. Question 9. कोष्ठगत पदानि प्रयुज्य संस्कृतवाक्यानि रचयत्. Means use words from brackets and make sentences. First, धृतराष्ट्र कौरव जनक अस. Means Dhritarashtra was the father of Kauravas. Answer, धृतराष्ट्र कौरवाणां जनकः आसीत्. Second, घटोत्कच जनार्दन संदेश आ प्लसनी नय. Means घटोत्कच bring the message of Janardhan. उत्तरं घटोत्कचः जनार्दनस्य सन्देशम् आनयति. थर्ड, अस्मद् दूतघातक न. Means we are not the killers of an envoy. उत्तरं वयं दूतघातकाः नः. फोर्थ, घटोत्कचः धृतराष्ट्रः प्लस नमः. Means घटोत्कच bows to Dhritarashtra. उत्तरं घटोत्कचः धृतराष्ट्रः प्रणमति. Question number 10. अधोलिखितानां प्रश्नानाम् उत्तराणि आङ्ग्लभाषायां लिखत. Means answer the following questions in English. First, what does Ghatotkacha advise Sakuni to do? Answer, Ghatotkacha advises Sakuni to give up the game of dice and be prepared to fight with the arrows. Second, why does Ghatotkacha call Duryodhan more cruel than a demon? Answer, Duryodhan tried to burn his own brothers Pandavas in a house made of lacquer. Even a demon would not do such a cruel thing. Quoting this evil deed, Ghatotkacha called Duryodhan more cruel than even a demon. Third one, describe Arjun's lamentation on Abhimanyu's death. Answer, lamenting the death of Abhimanyu in the battlefield, Arjun says, Alas, O son, the burning lamp of the Kaurav dynasty, the scion of Yadukul, leaving your mother Subhadra and myself, you went to meet your grandfather in the heaven. Number 11. Write short notes in English. First, character of Ghatotkacha. In spite of being the son of a demoness, Hidimba, Ghatotkacha behaves like a perfect gentleman. He does not forget to
mention the elders like Yudhishthir when he bows down to Dhritarashtra. He shows his respect for Dhritarashtra further by describing him as the source of all auspicious things. While talking with Duryodhan and Shakuni shows his skill in repartee, although the same. Ghatotkacha wins our sympathy and respect. And message conveyed by Sri Krishna. Ghatotkacha conveys Sri Krishna's message to Dhritarashtra first and a final message to all Kuru princes later. In the first message, Sri Krishna warns the old king Dhritarashtra about the grim future of losing 100 sons and asks him to be prepared. In the final message, Duryodhan and other princes are told that death would come upon them with the rays of the sun. Lord Krishna's message begins with short, beginning sentence Dharma Samachar, do what is right. Have regard for your kinsman, and the third sentence, whatever is your desire, fulfill here on the earth, prepares us for the final climax. Death will come upon you with the rays of the sun. Character of Sakuni, he was Duryodhan's maternal uncle and Gandhari's brother. He had been the advisor of Duryodhan in his wicked dealings with the Pandavas. He was finally killed at the hands of Sahadev in the great Mahabharat war. In this lesson, the insults Ghatotkacha.